श्रीगुरुभ्यो नमः। व्याख्यानं तु शंका चेदनुमास्त्येव न चेत् शंका ततस्तराम् इति कारिकायाः एव वर्तते। तत्रैव अयं विषयः आगतः अस्ति। अवतरणं किञ्चित् आदौ उक्त्वा अग्रे वदामि। तत्र एवं वर्तते, चार्वाकेण एवम् आक्षेपः क्रियते, यदुपलभ्यते तदस्ति, यन्नोपलभ्यते तन्नास्ति, ईश्वरादयः नोपलभ्यन्ते अतः न सन्ति इति। तर्हि पूर्वमपि एवं विधः आक्षेपः आसीत्। तत्र उच्यते अयोग्यत्वात् नोपलभ्यते इति वदामः, तदा प्रतिबन्धी एवम् उक्ता, शशशृङ्गमपि तर्हि अयोग्यं भवतु इति। इदानीं तु शशशृङ्गे अयोग्यं भवतु अयोग्यत्वादेव नोपलभ्यते, अस्तु तत् इति। एवं अयोग्यत्वादेव नोपलभ्यते परन्तु अस्ति। इदानीं तु प्रकृते कथम् उच्यते, अयोग्यं बाध्यते शृङ्गं अनुमानमनासि। एवम् इदानीं तु किम् उच्यते, यदि नोपलभ्यते अतः नास्ति इति यदि उच्यते तर्हि अनुमानादीनां प्रवृत्तिरेव न स्यात्। अनुमानादीनां प्रामाण्यं कः? हाँ, सत्वप्रसंगः। इयं तु प्रतिबन्धी उक्ता अस्ति। नाम यैः एवं एवं शशशृङ्गविषये उक्तं सिद्धान्ते इदं तु पूर्वपक्षिणा उक्तं। तत्र भोः शशशृङ्गम् अयोग्यं, शशशृङ्गमपि अयोग्यम् इति स्वीक्रियेत। एवं शशशृङ्गस्य अनुपलब्धिः श्वेता। अहं वदामि भोः, शशशृङ्गस्य अयोग्यत्वप्रयुक्ता अनुपलब्धिर्भवतु इति पूर्वपक्षी पृच्छति। ईश्वरविषये आरम्भे, तृतीयस्तबके आरम्भे ईश्वरः अयोग्यः अतः नोपलभ्यते इति उक्तं ग्रन्थकारेण। तथा चेत् शशशृङ्गमपि अयोग्यम् अतः नोपलभ्यते इति उच्यते। तावत् मात्रम्। न शशशृङ्गादीनां न, अनुमानमात्रोच्छेदापत्तिः इति मया उक्तम्। इति मया न उक्तमस्ति, मया न उक्तम्। विषयः कठिनः अस्ति। तं श्लोकम् अयं सम्यक् व्याख्याति। एवञ्च अनुमानादीनां प्रामाण्यमेव न स्यात् इति चेदिष्टापत्तिः तत्तु नैव अङ्गीक्रियते। प्रत्यक्षमेकमेव प्रमाणं खलु। तदा उच्यते तर्हि व्यवहारः सर्वोऽपि कथम् यदि अनुमानादिकं नाङ्गीक्रियते तर्हि व्यवहारः एव अयं महानुभावः सम्यक् वक्ष्यति। इदानीं तद् ऋषिवत् दृश्यते इति कृत्वा इतोपि सम्यक् वक्ष्यति। तर्हि व्यवहारः कथम् इति चेत् सम्भावनया एव व्यवहारः भवति। सर्वोऽपि सम्भावना हि सन्देहः एव उच्यते। तर्हि व्यवहारस्य प्रामाण्यं कथं, प्रामाणिकः व्यवहारः इति कथं वक्तुं शक्यते? तदा उच्यते संवादित्वमेव व्यवहारस्य किं सम्भावनायाः प्रामाण्यं। व्यवहारस्य प्रामाण्यं नाम संवादित्वमेव। अतः अन्यानि प्रमाणानि नैव वर्तन्ते, प्रत्यक्षम् एकमेव प्रमाणम् इति। किं व्यवहारः प्रामाणिकः नाम किम् इत्युक्तौ संवादि संभावना प्रयुक्तः व्यवहारः, तावदेव। इदमेव प्रामाण्यम्, इतरपेक्षया अन्यत् किञ्चित् प्रामाण्यं नास्ति इति। तदा उच्यते संभावना नाम सन्देहः। तर्हि संभावनया व्यवहारः भवति इत्यस्य कः अर्थः? संभावनासत्वे व्यवहारसत्वम् इदमेव। तर्हि उच्यते एवं सति दर्शन अदर्शनाभ्याम् अत्र श्रमः भवति। यतः दर्शनसत्वे व्यवहारः वर्तते, दर्शनसत्वे एककोटिनिश्चयः अस्ति, अतः संभावना नास्ति, सन्देहः न वर्तते।
तथापि व्यवहारः भवति तर्हि संभावनासत्त्वे व्यवहारः इति कथम्? यदि अदर्शनं तर्हि अभावनिश्चयः वर्तते, उभयथापि संभावना वर्णयितुं न शक्यते। किंच अनुपलब्ध्या अभावनिर्णयः एतावन्मात्रं यदि त्वया उच्यते तर्हि गृहात् बहिः गतः चार्वाकः गृहं कदाचिदपि पुनः नागच्छेत्। कुतः? इति पत्नी एवं बहिः गतः पुत्रं पत्नीं वा धनादिकं वा किमपि न पश्यति तर्हि अनुपलब्ध्या अभावनिश्चयः, तर्हि कुतः गृहं प्रति पुनः आगन्तव्यम्? अतः तस्य पुनः गृहे आगमनमेव न स्यात्, सोरस्ताडम् आक्रोशम् एव कुर्यात् इति। स्मृत्या निर्वाहः इति चेत् प्रतियोगी स्मरणम् अभावावधारणे एव कारणम्। स्मरणे सति अभावः एव निश्चीयते, न तु तेन प्रवृत्तिः तत्र भवति। प्रत्यक्षातिरिक्तं किमपि प्रमाणम् एवं प्रत्यक्षातिरिक्तं प्रमाणं तु किमपि नास्ति तस्य मते। अभावावधारणे प्रतियोगिज्ञानं कारणं। भवान् अत्र समययापनं जातं, समाप्तम्, इदमेव एतावदेव न, इतः परं तत्रैव खलु श्लोकः इदम् उक्त्वा खलु तत्र गन्तव्यं भवति। अतः अभावज्ञानं प्रति कारणं। गृहे पुत्रसत्वम् उपलभ्यते वा? तस्य नोपलभ्यते खलु। अनुपलब्धिः अभावसाधिका, एतावदेव खलु उक्तम्। तावदेव। एवं इदानीं मास्तु, इदानीं गृहं पुत्रवत् इति ज्ञानजनकमस्ति वा किञ्चित्? तर्हि गृहाभावः निश्चितः, तर्हि गृहे प्रवृत्तिः कथम्? यद् नोपलभ्यते तन्नास्ति इति खलु उक्तम्। अनुपलब्धिः अभावसाधिका, गृहं ज्ञायते वा इदानीं? प्रत्यक्षमात्रस्य प्रमाणत्वम् अङ्गीकुर्वता तेन अनुपलब्धिः अभावसाधिका इति कथं वक्तुं? यद् नोपलभ्यते एवं प्रमाणान्तरं वा इदं न प्रमाणान्तरं, तर्हि अभावः कथं सिद्ध्यति? तथा अभिप्रायः नास्ति। तथा अभिप्रायः नास्ति। एकक्षणं, तत्र तथा अभिप्रायः नास्ति। प्रत्यक्षमेकं प्रमाणं। तत्र गृहात् बहिर्निर्गतः, तस्मिन् समये गृहे विद्यमानः चार्वाकः न दृष्टः इति कृत्वा नास्ति इति निश्चिन्वन्ति, तावदेव। तत्र तु नास्ति इति अनुपलब्धिः इत्यस्य उपपादनं, अनुपलब्धिः प्रमाणान्तरमिति नास्ति। तर्हि किं भवति? प्रत्यक्षमेकं प्रमाणं, प्रत्यक्षाभावात्। तर्हि गृहे पुत्रसत्त्वे प्रत्यक्ष प्रमाणम् अस्ति वा? श्रूयतां कृपया श्रूयतां। प्रत्यक्षाभावादित्यस्य प्रत्यक्षाभावेन भावात् प्रमाणादिति मया नोच्यते। प्रत्यक्षाभावस्तु अनुपलब्धिरेव। तत्र तु प्रत्यक्षं प्रमाणं, अभावेपि प्रत्यक्षं वक्तव्यं। तथा नास्ति आचार्य। तत्र प्रत्यक्षं प्रमाणं, यदा प्रमाणं नास्ति तर्हि प्रमेयस्य अवगतिः नास्ति। प्रमाणं नास्ति, प्रत्यक्षं प्रमाणं नास्ति, अभावनिश्चयः जातः। तथा मास्तु। गृहात् बहिर्गतः चार्वाकः, गृहात् बहिर्गतः चार्वाकः गृहं प्रति किं ज्ञात्वा आगच्छेत् इति प्रश्नः। तन्न वक्तव्यं, तावदेव। तस्य पुनः अभावनिश्चयो जातः इति न। सः चार्वाकं न जानाति। तत्र चार्वाकविषयकप्रत्यक्षं बहिर्निर्गतश्चार्वाकः, तद्विषयकप्रत्यक्षं न जातम् इत्येतावन्मात्रेण तस्याः पत्न्याः कष्टं भवति। नास्ति, सत्तावेदकं प्रमाणं नास्ति। अस्ति इति न वक्तव्यम्। सत्तावेदकं प्रमाणं वर्तते चेदेव तत्र तस्मिन् देशे प्रवृत्तिः सम्भवति। अतएव ग्रन्थेपि प्रमाणम् इति शब्देन स्मृतिः स्वीकर्तुं शक्यते। इदानीं स्मृतिः न स्वीकृता। अत्र एतैः कदाचित्
विस्मृत्य तथा नाम तेन तु उक्तमस्ति ग्रन्थे तु प्रतियोगिस्मरणेन प्रवर्तते इति चेत् तदा उक्तं प्रतियोगिस्मरणम् अभावावधारणे एव कारणं वर्तते न तु अधिक देशे प्रवृत्त्यर्थम् इति विपरीतमेव उक्तम्। अभावनिश्चायकमेव स्मरणं अभावनिश्चयः मास्तु तावदापि चार्वाकस्य गृहे पुनरागमन हेतु ज्ञानं सम्पादयितुं तत्र अस्तु अग्रे गच्छामि अग्रे मास्तु तत्रैव गच्छामि शङ्का चेत् अनुमानम् अस्ति किल तत्र वदतु तत्र महान् विषयः अस्ति नैयायिकानां विषयः एतत् खण्डनखण्डकारस्य श्लोकः एवम् उच्यते खण्डनखण्डकारस्य श्लोकः तत् तर्कशङ्कावधि कुतः इति तेन पृष्टमस्ति तत्र पङ्क्त्यर्थः वक्तव्यः मूलार्थः वक्तव्यः तर्हि अप्रयोजकः कुत्र अन्तर्भवति इत्यादिकं पृष्टमस्ति मया प्रगतवर्षे कदाचित् शृङ्गगिरवाक्यार्थः एव तर्हि एवं प्रश्नः भवति अनुपलब्ध्या अयोग्यपदार्थस्य निषेधः क्रियते न वा उभयथापि अत्र दूषणं वर्तते यतः यदि अनुपलब्ध्या अयोग्यपदार्थस्य निषेधः क्रियते ईश्वरः न सिद्ध्यति अनुपलब्धिः वर्तते अतः तस्य निषेधः एव जातः। यदि अनुपलब्ध्या अयोग्यपदार्थनिषेधः न भवति तर्हि सर्वमपि अनुमानम् अयोग्य उपाधि सहितम् उपाधिना दुष्टम् अतः किमपि अनुमानं प्रमाणं न भवेत्। सर्वस्यापि अनुमानस्य सोपाधिकत्वापत्तिः तथा च अनुमान प्रामाण्य उच्छेदः अथ च आवापोद्वापादि रूप अनुमान मूलक व्यवहार ग्राह्या शक्तिः अधुना न वर्तते यतः शक्तिग्राहकम् अनुमानमपि सोपाधिकम् अतः दुष्टम् तस्मात् शक्तिः अपि न सिद्धा अतः शब्दस्यापि प्रामाण्यं न स्यात् शक्तिग्राहकं प्रमाणं नास्ति। अतीन्द्रिय उपाधिः अस्ति इति निश्चयो वा तद् क्रमेण उच्यते तद् दूष्यते अग्रे। तस्मात् एवं रीत्या कस्यापि अनुमानस्य प्रामाण्यं न स्यात् इति मुख्या अत्र आशंका। तदुपरि एकदेशी एवं वदति उपाधिविधूननस्य आवश्यकता नास्ति किन्तु चतुःपञ्च रूप संपत्ति मात्रेण व्याप्तेः ग्रहः भवति। कानि तानि रूपाणि पक्षवृत्तित्वं सपक्षवृत्तित्वं विपक्षव्यावृत्तत्वम् असत्प्रतिपक्षितत्वम् अबाधितत्वम् सर्वत्रापि हेतौ पञ्चानामपि रूपाणां सम्पत्तिः अपेक्षते इति निर्बन्धो नास्ति चतुर्णां जाता चेत् पर्याप्तम्। उपाधिरस्ति चेत् सर्वं भवति। एवम् उपाधिः अस्तु नाम एतेषां रूपाणां यदि ग्रहणं जातं तर्हि तत्र व्याप्तिग्रहः भवति अनुमितिः जायते इति। कुत्र चतुर्णां रूपाणामेव सम्पत्ति यथा तद्विषये उच्यते केवलान्वयी स्थले विपक्षवृत्तित्वा भावः इति रूपं नास्ति विपक्ष अप्रसिद्ध्या अतः चतुर्णामेव रूपाणां ग्रहणं। केवल व्यतिरेकी स्थले सपक्षवृत्तित्वं नास्ति अतः तावतापि चतुर्णां रूपाणां ग्रहणं जातं तेन व्याप्तिग्रहः तेन अनुमितिः। एतेषां रूपाणां ग्रहणं कथम् इति चेत् सपक्षदर्शन असपक्ष अदर्शनाभ्याम् इति उक्तम्। तस्मात् इदं यत्र वर्तते रूपसम्पत्तिः व्याप्तिग्रहः अनुमितिः। एवं सति सोपाधिकः अपि हेतुः भवेत् अप्रयोजकोऽपि हेतुः स्यात् इति आशंका। तदा उच्यते भवतु यदि भूयोदर्शनं वर्तते भूयोदर्शन अविप्लवे तस्यापि हेतुत्वं भवतु। यतः यदि भूयोदर्शनं सम्यक् वर्तते तर्हि अप्रयोजकः नाम कः? किम् अप्रयोजकः नाम साध्यं प्रति अकार्यम् अथवा साध्यं प्रति अकारणम् उभयथापि सामान्यतो दृष्टम् अनुमानम् अप्रयोजकं भवेत्। यतः तत्र हेतुः कार्यरूपोऽपि न वर्तते कारणरूपोऽपि नास्ति साध्यं प्रति अतः साध्यं प्रति अकार्यत्वं साध्यं प्रति अकारणत्वम् इदमेव अप्रयोजकत्वम्। किम्
एवं निर्बन्धः नास्ति कारणेनापि कार्यस्य अनुमानं भवति उदाहरणं वदामि परन्तु हाँ, सामग्र्या भवति तथा नास्ति साक्षात् कार्यत्वं हेतोः इति निर्बन्धः नास्ति धूमस्य अस्ति किल तत्र मथुरानाथैः उक्तमस्ति श्रूयतां मथुरानाथैः उक्तमस्ति अनुग्राहकः तर्कः उच्यते किल अनुग्राहकस्तर्कः यत्र उच्यते तत् सर्वत्रापि कार्यकारणभावः वक्तव्यः इति तेषाम् आशयः वर्तते तत्र मुक्तावल्याम् अनुकूलस्तर्कः नित्य अत्यन्ताभावयोः तत्र कुत्र अस्ति ईश्वरानुमाने अस्ति किल तत्र अत्यन्ताभावयोः एवं नास्ति इति तत् तैः उक्तमस्ति तद् आश्रित्य एव एतैः उक्तमस्ति दिनकर तत्र मुक्तावल्यां वा रामरुद्रीय वर्तते तैरुच्यते सत्तावान् जातेरित्यत्रापि परम्परया कार्यकारणभावः कश्चित् अस्माभिः कल्पनीयः इति उक्तम् स्थलम् अनन्तरं वदामि आलोच्य तर्हि अप्रयोजकशब्देन साध्यं प्रति अकार्यम् अकारणं वा इति अर्थः न तर्हि एवं भवतु प्रयोजकशब्दार्थः सामग्री तद्भिन्नः तदेकदेशरूपो वा अप्रयोजकः इति भवतु तदा उच्यते इदमपि न सम्यक् यतः सिद्धान्तिना एव अयं घटवान् कपालद्वयसंयोगवत्वात् इति अनुमानम् उच्यते अत्र इदानीं कपालद्वयसंयोगः कारणेन कार्यस्य अनुमानं न सामग्री रूपं किन्तु सामग्री एकदेशः अतः अप्रयोजकत्वम् अत्र अतिप्रसक्तम् अतः अप्रयोजकत्वम् एतादृशमपि न तर्हि व्यभिचारी अप्रयोजकः इति भवेत् तदा उच्यते यदि व्यभिचारः निश्चितः तर्हि स एव दोषः किमर्थम् अप्रयोजकत्वं वक्तव्यं यदि न निश्चितः तर्हि दोषत्वं कथं तदा उच्यते शङ्का भवतु व्यभिचारशङ्का तर्हि निर्बीजा व्यभिचारशङ्का सर्वेषु अनुमानेषु भवितुमर्हति एवं तर्हि सर्वमपि अनुमानं सोपाधिकमेव भवेत् अप्रयोजकमेव भवेत् अतः एवमपि वक्तुं न शक्यते तर्हि क्लुप्त सामर्थ्येन अक्लुप्त सामर्थ्यः अप्रयोजकः इति भवतु तर्हि एकस्मिन् हेतौ साध्य साधन सामर्थ्यं क्लुप्तं तर्हि अन्यः कल्प्य सामर्थ्यवान् अप्रयोजकः इति भवतु तदा उच्यते एवमपि न यतः सिद्धान्तिना एव विनाशित्व साधनार्थं क्वचित् कार्यत्वं हेतुत्वेन उच्यते क्वचित् सावयवत्वं हेतुत्वेन उच्यते अतः एकत्र क्लुप्तं सामर्थ्यम् अस्ति चेदपि अन्यत् तत्र स्वीक्रियते हेतुत्वेन स्वीक्रियते अतः एवमपि अप्रयोजकत्वं वर्णयितुं न शक्यते तस्मात् कथमपि अप्रयोजकत्वं परिष्कर्तुं न शक्यते इति कारणात् अप्रयोजकः हेतुः अपि सद्धेतुः स्यात् इति दूषणं न सङ्गच्छते अतः उपाधिसत्त्वेपि रूपसम्पत्त्या व्याप्तिग्रहः अनुमितिः सम्भवति इति एकदेशिनाम् आशयः तदा उच्यते इदं न सम्यक् यतः व्यभिचारशङ्का यत्र सः हेतुः अप्रयोजकः इति प्रश्ने भवता निर्बीजा शङ्का स्यात् इति उक्तं तत्र बीजम् अस्माभिः वक्तुं शक्यते यतः अयं हेतुः व्यभिचारी अयं न इत्यत्र निर्णायकं किमपि नास्ति निर्णयः पूर्वं कर्तुं केवलं भूयोदर्शनमात्रेण कर्तुं न शक्यते अतः विद्यमानमेव भूयोदर्शनं शङ्कां जनयितुं समर्थम् अतः बीजं भवति भूयोदर्शनं शङ्कायाः तर्हि यत्र भूयोदर्शनं वर्तते तत्र शङ्का सम्भवति तर्हि शङ्का वर्तते चेत् भूयोदर्शने सत्यपि तत्र शङ्का वर्णयितुं शक्यते अतः अप्रयोजकः इत्यस्य यत्र शङ्का वर्तते सः इत्येव वक्तव्यं तर्हि शङ्का सर्वत्रापि सम्भवति खलु तर्हि व्यभिचारी अयं हेतुः अयं न व्यभिचारी इति निर्णयः कथं कर्तव्यः तदा उच्यते यः हेतुः सोपाधिकः सः व्यभिचारी यत्र उपाधिः न वर्तते सः अव्यभिचारी इति निर्णयः कर्तुं शक्यते तर्हि जिज्ञासा एवं भवति उपाधिना व्यभिचारशङ्का निवर्त्यते इति वक्तव्यम् एवं
सक्रमं तत्क्रमं एवं तं क्रमं वदामि। तर्हि यदि सर्वेषु अनुमानेषु यदि शङ्का भवति तर्हि शङ्कायाः वारणं कर्तुमेव न शक्यते खलु। किञ्च अनुमानं प्रमाणमेव न इति पूर्वमेव उक्तं, सर्वत्रापि व्यभिचारशङ्का सम्भवति। तत्र एवं समाधानम् उच्यते, शङ्का चेदनुमास्त्येव इति खलु उक्तम्। अयम् अंशः अत्र उपयुज्यते। यतः भूयोदर्शनसत्त्वेपि देशान्तरे कालान्तरे वा अयं हेतुः साध्यं व्यभिचरिष्यति इति खलु वक्तव्यं। देशान्तरनिर्णयः कालान्तरनिर्णयो वा कथं जातः? एवं कालभेदेन अथवा विभिन्नकाले इदानीम् अस्मिन् अधिकरणे अयं हेतुः साध्यसमानाधिकरणः, व्यवहितदेशे हेतुः अस्ति साध्यं नास्ति व्यवहितदेशः इति खलु वक्तव्यम्। इति शङ्का वक्तव्या। तस्मिन् देशे हेतुः अस्ति साध्यं नास्ति, सः देशः कथं ज्ञातः? अनुमानेन इत्येव वक्तव्यम्। अथवा तस्मिन् काले हेतुः अस्ति साध्यं नास्ति इति वक्तव्यं। तर्हि सः कालः कथं ज्ञातः? अनुमानेन इत्येव वक्तव्यम्। एवं मुहूर्त याम अहोरात्र मास ऋतु अयन संवत्सरादिः भाविना भवन् मुहूर्तादयः अनुमेयाः एव इति काचित् पङ्क्तिः अस्ति तत्र। तर्हि यदि अहोरात्रपूर्वकम् इत्युक्तं किल, तद्वदेव। तर्हि यदि शङ्का वर्तते तर्हि अनुमानम् अस्ति। अनुमानातिरिक्तम् अन्यत् प्रमाणमेव न अङ्गीक्रियते खलु। केवलं प्रत्यक्षमेकमेव प्रमाणं तत् प्रवर्तते वा तत्र? तत् न प्रवर्तते। तर्हि यदि शङ्का वर्तते तर्हि प्रत्यक्षातिरिक्तं प्रमाणम् अस्ति एव। अनुमानेनैव खलु ज्ञातव्यं भवति। यदि शङ्का नास्ति तर्हि विद्यमानमेव अनुमानं साधकं। तर्हि न चेत् शङ्का ततस्तराम्। यदि शङ्का न वर्तते तर्हि इदमेव अनुमानं साधकं भवति। तर्हि अनुमानं तु सिद्ध्यति। तर्हि तदा पूर्वपक्षी पृच्छति, भवतु अनुमानं स्वीकुर्मः, सुहृद्भावेन पृच्छामि, शङ्कायाः वारणं कथं? तदा उच्यते तर्केण भवति। व्याघातावधिराशङ्का किं तर्कशङ्कावधिर्मतः इति अस्ति। व्याघातावधिराशङ्का नाम व्याघातपर्यन्तम् आशङ्कनीयम् इति लोकमर्यादा। तदेव हि आशङ्क्यते। एवं येन स्वकार्यप्रवृत्तिव्याघातादयः न भवन्ति इति लोकमर्यादा। न भवन्ति इति। तथा च किमुच्यते? तर्केण शङ्कायाः वारणं भवति। तत् कथम् इति एकस्मिन् स्थले प्रदर्शयामि। पङ्क्त्यर्थकः व्याघातावधिः आशङ्का समासः कथम्? व्याघातः अवधिः अस्याः स्त्रीलिङ्गशब्दः व्याघातावधिः आशङ्का। तर्कशङ्कावधिः इत्यत्र शङ्कायाः अवधिः नाम नाशकः इति। तर्के सति अग्रे शङ्का न कर्तव्या। पूर्वावधिः एव तर्कः पूर्वावधिः, तर्कोत्तरं तु आशङ्का न भवति इति। तर्हि यथा वह्निमान् धूमात् इति इत्येव स्थलम्, अत्र शङ्का द्विविधा भवति। धूमः सोपाधिको न वा अथवा धूमः वह्निव्यभिचारी न वा इति। तर्हि एतत् शङ्का कर्तुः धूमाधिकरणं विपक्षत्वेन ज्ञातुम् इष्टमस्ति। अयं शङ्काकर्ता धूमाधिकरणं वह्न्यभावाधिकरणं भवतु, वह्न्यभावाधिकरणत्वेन अस्य अधिकरणस्य ज्ञानं मे भूयात् इति इच्छति। एतादृश इच्छया तज्ज्ञान उपायस्य अन्वेषणं कुर्वन् व्याप्तिज्ञानप्रतिबन्धिकां शङ्काम् उद्भावयति। तदा एवं तर्कः अत्र उभयथापि प्रयुज्यते। सोपाधिकत्वशङ्कायां यदि धूमः स्व अव्यापक वह्निव्यापक किञ्चित् धर्मकः भवेत्, सोपाधिकः स्यात्, तर्हि धूमः वह्निजन्यो न स्यात् इति आपत्तिः। एवमेव यदि धूमः वह्न्यभावाधिकरणवृत्तिः भवेत् तर्हि वह्निजन्यो न स्यात् इति तर्कः। तर्हि अयं तर्कः किं करोति इत्युक्तौ शङ्का कर्तुः उपाधिकोटौ
व्यभिचार तज्जन्य तदायत्त व्यभिचारकोटौ वा अनिष्टम् आपादयति। नाम धूमाधिकरणं यदि विपक्षत्वेन ज्ञातं तर्हि तज्ज्ञानम् अनिष्ट साधनम्। किम् अनिष्टम् इत्युक्तौ वह्निधूमयोः कार्यकारणभावभङ्गः अथवा भङ्गज्ञानं तत् साधनम् इदं विपक्षज्ञानं भवति। अतः एतादृश अनिष्ट साधनता विपक्ष ज्ञानेच्छुः ज्ञानेच्छायाः वर्तते। अतः विपक्षत्वेन ज्ञानं नेष्टव्यम्। अतः एवं शंका न कर्तव्या। अनवस्था दोषः भवेत् तदा उच्यते प्रवृत्ति विघातकेन तर्केण तत्र वारणं कर्तुं शक्यते। तत्र तु अन्यथापि व्याख्याने वारणं कृतमस्ति। तत्र नियतत्वं स्वरूपविशेषः इति स्वरूपसम्बन्धविशेषः इति व्याप्तिघटितं व्याप्तकारणत्वम् अनुक्त्वा इत्येवमपि वक्तुं शक्यते। भवता किमुक्तं? न प्रवृत्तिविघातकतर्कपर्यन्तं प्रवृत्तिविघातकतर्कं, परन्तु अत्र तु व्याप्तिः घटकीभूता इति प्रश्नः। अत्र तु ग्रन्थकारेण किम् उक्तम्? इदं तु कार्यकारणभावस्तु उभयवादी सिद्धः वर्तते। यदि वह्निर्न स्यात् तर्हि धूमोऽपि न स्यात् इति तर्कः अस्ति किल? न अस्य तर्कस्य यदि वह्निः व्यभिचारी स्यात् इति तर्कः अस्ति किल? को भेदः? कः प्रथमस्तर्कः कः द्वितीयस्तर्कः? न तथा न द्वितीय प्रथम द्वितीयता इति न शङ्काभेदेन उच्यते। यदि उपाधित्व शङ्का तर्हि तर्कस्य आकारः एवं, व्यभिचार शङ्का यदि तर्हि आकारः अन्यः। उपाधित्व शङ्कायां यदि धूमः सोपाधिकः स्यात् तर्हि वह्निजन्यो न स्यात् इति। द्वितीयं यदि वह्निर्न स्यात् तर्हि धूमोऽपि न स्यात् इति कुतः उच्यते? अयं तु प्रथमस्तर्कः। यदि वह्निर्न स्यात् तर्हि धूमोऽपि न स्यात् इति वदति। तदनन्तरं पृच्छति सः वह्निर्न स्यात् वन्यभावाधिकरणं धूमो न स्यात् कुतः? धूमवान् भवति इति पृष्टे तदा उच्यते तर्हि धूमः वह्निजन्यो न स्यात् इति। एवं तथा च एवं रीत्या विपक्षता ज्ञानम् अनिष्ट साधनम् इति ज्ञापयित्वा तर्कः व्यभिचारशङ्का निवर्तकः भवति। तथा च विच्छन्न विपक्षेच्छा इच्छस्सन् प्रमाता अयं तादृश भूयो दर्शनेन व्याप्तिं गृह्णाति अग्रे तस्य अनुमितिः भवति। तत्र श्लोकः यावच्चा व्यतिरेकत्वं शतांशेन कुमारभट्टः श्लोकः किल? एवं स्वपक्षस्य कुतस्तावत् हेतोर्गमनिका बलम् यावच्चा व्यतिरेकित्वं शतांशेन गम्यते। अनन्तरं अन्ये परप्रयुक्तानाम् इदं तु श्लोकवार्तिके तदेव मया अन्ये परप्रयुक्तानां हेतूनाम् उपजीवकाः व्याप्तीनाम् उपजीवकाः तैर्दृष्टैरपि नैवेष्ट व्यापकांशावधारणा। तथा च अन्ते इदम् उक्त्वा समापयितवान् पञ्चनिमेषेषु अप्रयोजकः कुत्र अन्तर्भवति। तर्हि अप्रयोजकः कुत्र अस्य सारः एवमेव जातः। यत्र अनुकूलतर्कः वर्तते सः हेतुः अप्रयोजकः न भवति, यत्र अनुकूलतर्कः नास्ति सः अप्रयोजकः भवति। तर्हि अप्रयोजकः कुत्र अन्तर्भवति इति चेत् एके वदन्ति सिद्धसाधनवत् अतिरिक्तः एव हेत्वाभासः इति। तर्हि पञ्चत्वसङ्ख्या सूत्रकारेण उक्ता सा कथं सङ्गच्छते इत्युक्तौ तत्तु उपलक्षणमेव इति आशयः। तदा उच्यते अयं तु सूत्रकारेण उक्तः विभागः न्यूनाधिकसङ्ख्या व्यवच्छेदफलकः वर्तते। अतः उपलक्षणत्वं न वक्तव्यं, क्लुप्तेव अन्तर्भावः। वार्तिके एकोननवतिः हेत्वाभासः उक्तः इति श्रुतं। तत्र टीकाकारैः 80-100 तद् हेत्वाभासः उक्तः इति। वैशेषिकदर्शने तु 3 हेत्वाभासः उक्तः। असिद्धः, अनपदेशः, असन्न किमस्ति विरुद्धः इति किम् उक्तमस्ति। अस्माभिः इदमेव कण्ठस्थीकर्तुं न शक्यते।
पञ्चहेत्वा तदा उच्यते अप्रयोजकस्य असिद्धावेव अन्तर्भावः। कथम् इत्युक्तौ सिद्धेः अभावः असिद्धिः, सिद्धिः नाम व्याप्यस्य पक्षधर्मता प्रतीतिः, तदभावः असिद्धिः। सा कुत्र भवति इत्युक्तौ यत्र व्याप्तेः भङ्गः अथवा पक्षस्य भङ्गः अथवा पक्षधर्मतायाः वा भङ्गः यत्र तत्रैव तादृशी व्याप्यस्य पक्षधर्मता प्रतीतिः न जायते। वदन् तत्र व्याप्तेः भङ्गः अन्यथा सिद्धिः, पक्षस्य भङ्गः आश्रया सिद्धिः, स च द्विविधः। क्वचित् स्वरूपस्य भङ्गः, क्वचित् विशेषणस्य पक्षत्वस्य भङ्गः। पक्षत्वस्य असिद्धिः एवम् असिद्धिः सा आश्रया सिद्धिः। एवं पक्षधर्मतायाः यत्र असिद्धिः सा स्वरूपा सिद्धिः। किमर्थम् उक्तम्? सिद्धसाधनस्य पक्षत्वस्य असिद्धिः इति प्रयोगः कथम् तदर्थं एवं सिद्धसाधनं यत्र पक्षत्वं सन्देहरूपं, पक्षत्व अभावः इति वक्तुं शक्यते किल? पक्षत्वस्य असिद्धिः पक्षत्व अप्रतीतिः इति व्याख्यानम्। एवं तर्हि सिद्धसाधनं द्वितीयायाम् आश्रयासिद्धौ अन्तर्भवति। अत्र शेषाधीशाविरह विशिष्ट सिद्ध्यभावस्य अभावे पक्षत्वेन प्रतीतिः अस्य न भवति इत्यर्थः। अतः पक्षत्वेन अप्रतीतिः इति। अलं वा? तथा च सिद्धसाधनं तत्र एवं सत्यं सत्यं पङ्क्तिसमन्वयार्थं प्रयत्नः कृतः, अन्यथापि कर्तुं शक्यते इति। अस्य तु अप्रयोजकस्य तु अन्यथा सिद्धौ एव अन्तर्भावः इति एवम् उक्त्वा व्याप्यत्वा सिद्धवन्तः। एवं तत्सा एव अन्यथा सिद्धिः इति शब्दः तत्र अस्ति। व्याप्यत्वा सिद्धे व्याप्यत्वं यस्य असिद्धं सः अन्यथा सिद्धः इति प्रयोगः कृतः। व्यभिचारस्य एवं भवतु मुखभेदेन तत् दूषकं भवति, दूषकता अपि तत्र तथा च एतावत् एतत् कारिकायाः व्याख्यानावसरे उक्तम् इति उक्त्वा विरमे। तत्र ईश्वरसाधनार्थं प्रवृत्तः उदयनाचार्यः तत्र कार्यायोजनधृत्यादेः पदात् प्रत्ययतः श्रुतेः इत्यादौ तत्र प्रत्ययतः इति यदस्ति तन्निरूपणावसरे अयं विषयः आगच्छति।